ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रक्षितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रक्षितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहर ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रक्षितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा